पेज 127 सप्तविंशत्यधिक-100 पृष्ठः 31 पाठः कतिवारं पठानि उत्तमपुरुष लोट प्रयोगः अहं कतिवारं पठानि how many times shall I read कतिवारं how many times वारम् अद्य आरभ्य एतत् सम्भाषणम् उच्चैः पठत छात्राः आचार्य प्रणामाः greeting the teacher नमस्कारं सर इति आचार्यः प्रणामाः सर्वे समागताः वा all are assembled va question mark it will be used or for or also va is used छात्राः आम yes sir आचार्यः साधु okay ह्यः पाठितान् गीताश्लोकान् सर्वे कण्ठस्थीकृतवन्तः किम् ह्यः पाठितान् गीताश्लोकान् yesterday taught गीताश्लोकास् सर्वे कण्ठस्थीकृतवन्तः किम् all have by hearted is it योगेशः क्षम्यतां श्रीमन् अहं न कृतवान् sorry sir अहं न कृतवान् I have not done किन्तु एकवारं पठितवान् once I read एकवारं means one time I read संजयः अहं पञ्चवारं पठितवान् the other fellow said संजयः अहं पञ्चवारं पठितवान् I read 5 times श्रद्धा one girl श्रीमन् अहं पञ्चवारं पठितवती see lady that's why पठितवती अहं पञ्चवारम् इति उक्तवती आचार्यः समीचीनम् ओके योगेश त्वमपि वारं वारं पठ you also read every time वारं वारं again and again पठ लोट मध्यमपुरुष पठ you read एकवारं पठनेन अर्थबोधः न भवति reading once it will not give meaning to you you will not understand यदा वयं त्रिवारं चतुर्वारं वा पठामः तदा सम्यक् अवगन्तुं शक्नुमः यदा वयं त्रिवारं चतुर्वारं वा पठामः when we read 3 times or 4 times tada then samyak avagantum shaknumah we can understand very well astu okay idanim sarvepi dvivaram shlokan uchcharayantu now you all dvivaram shlokan uchcharayantu 2 times you repeat the shlokas तदनन्तरं नूतनान् श्लोकान् पठामः then new shlokas we will read छात्राः श्रीमन् अद्य आरभ्य वयं वारं वारं पठामः from today we will read again and again वारं वारं again and again पठामः आचार्यः अद्य आरभ्य अहं श्लोकं एकवारं वदामि from today I tell only once एकवारं वदामि भवन्तः तमेव श्लोकं द्विवारं वदन्तु I will tell once you tell 2 times त्वं तं भवन्तः you all तमेव श्लोकं that श्लोका एव द्विवारं वदन्तु 2 times you repeat छात्रा तथैव भवतु श्रीमान okay let it be like that
कोष्टके दत्तानां शब्दानाम् उपयोगेन यथोदाहरणं वाक्यानि रचयत। उदाहरणं दीपावलीवर्षे एकवारं दीपावली वर्षे एकवारं भवति। Once in a year Deepavali will be there. गुरुः छात्रान् एकवारं पाठयति। भवान् बहुवारं पठिष्यति। वर्षे कदा वयं नवरात्रोत्सवम् आचरामः? शिशुः दिने वारं वारं दुग्धं पिबति। अहम् अद्य आरभ्य सत्यं वदामि। From today I will tell the truth. Next page, 128 page number. द्वात्रिंशत् पाठः शनैः शनैः उपरमेत्। उपरमेत् शान्तिं प्राप्नुयात्। शान्ति प्राप्नुयात्। उपरमेत् शनैः शनैः उपरमेत्। Slowly we will get shanti. अस्मिन् पाठे शीघ्रं मन्दम् उच्चैः शनैः सम्यक् एतानि पदानि अत्र वयं पठामः। अश्वः शीघ्रं गच्छति। गजः मन्दं गच्छति। It goes slow. अश्वः शीघ्रं गच्छति। It goes fast. गजः मन्दं गच्छति। It goes slowly. सिंहः उच्चैः गर्जति। It roars loudly. उच्चैः। चटकः शनैः शब्दं करोति। चटकः शनैः शब्दं करोति। Slowly with a low voice. Chataka means sparrow. Kurivi. Sparrow. Gayika samyak gayati. Sings well. Balika samyak pathati. She reads well. Etat bhojanam uttamam asti. This is good food. Abhyasaha. Shighram mandam samyak उच्चैः शनैः एतेषु उचितेन शब्देन रिक्तस्थानानि पूरयता। भीमः भोजनं करोति। भीमः शीघ्रं भोजनं करोति। श्रीकृष्णः रथं चालयति। श्रीकृष्णः रथं वेगं शीघ्रं रथं चालयति। क्षेपणी शीघ्रं गच्छति। क्षेपणी सैटेलाइट क्षेपणी। क्षेपणी शीघ्रं गच्छति। mandam means slowly. Satellite goes slowly. Okay. शीघ्रं गच्छति। शीघ्रं गच्छति। सैनिकानां पत्न्यः शनैः विलपनं कुर्वन्ति। विलपनं वीपिंग। उच्चैः विलपनं करोति। कूर्मः मन्दं गच्छति। tortoise न शृणोमि किञ्चित् I am not able to hear. Uccaihi vadatu. Tell loudly. Etat pustakam bahu samyak asti. Bhimaha dash pakam karoti sma. Mandam samyak pakam karoti sma. Vruddhaha
शनैः वदति बुद्धिमान् सम्यक् अवगच्छति एतादृश वाक्यानां प्रश्नकरणे कथम् इत्यस्य अव्ययस्य प्रयोगः भवति कथम् हौ that is adverb अव्ययम् संस्कृते अव्ययम् इति वदन्ति अव्ययस्य प्रयोगः भवति कथम् यथा भीमः कथं भोजनं करोति भीमः मन्दं भोजनं करोति वा सम्यक् भोजनं करोति अवधेयम् We'll stop there. अत्र स्थापयामः वा अस्तु